पंगुम लंघयते गिरिम यत्कृपात्तमहं वन्दे परमानंदम माधवम। गतदिने अस्माभिः नामार्थयोर अभेद संसर्ग एव इति व्युत्पत्ति विषये चर्चा कृता आसीत्। तत्र अस्याः व्युत्पत्तेः व्यभिचारः अस्ति न वा इत्यत्र महान् चर्चा कृतः हरिदीक्षितेन शब्दरत्ने। तत्र अयम् अंशः आगतः प्राप्तोदकादौ द्वितीयार्थादौ बहुब्रीहौ अस्याः व्युत्पत्तेः प्राचां दीक्षितानां मतेन व्यपेक्षावादे व्यभिचारः अस्ति, किंतु यदा एकार्थी भावः अंगीक्रियते वैयाकरण सम्मतः तदा तत्र व्यभिचारो नास्ति। किंतु नागेश मते नव्यानां मते तत्र व्यपेक्षावादः स्यात्, एकार्थी भाववादः वा भवेत्, उभयत्रापि व्यभिचारो नास्ति इति गतदिने अस्माभिः उक्तम्। इदानीम् अन्ते एकः प्रश्नः आगतः, तस्यापि समाधानं गतदिने कृतमस्ति। व्युत्पत्तेः व्यभिचारः बहुव्रीहौ प्रदत्तः ग्रन्थकर्त्रा। अत्र उच्यते किमर्थं बहुव्रीहि पर्यन्तं धावनं, यदि तत्पुरुषे एव व्युत्पत्तेः व्यभिचारः दातुं शक्यते इति कस्यचित् शंका आसीत्। तां शंकां समाधत्ते भो तत्पुरुषेऽपि व्यभिचारः नास्ति। कुतः? यथा बहुव्रीहिः वृत्तिः तथैव तत्पुरुषः अपि समासवृत्तिः। अतः यथा बहुव्रीहौ एकार्थी भावः एको उपस्थितिः तत्र व्युत्पत्ते व्यभिचारः नास्ति, तथैव तत्पुरुषेऽपि व्यभिचारः नास्ति इति प्रतिपादितम् अनेन ग्रन्थेन। तथा हि स ग्रन्थः एतेन राजपुरुषः इत्यादौ व्यभिचारः राजपदार्थ पुरुष पदार्थयोः स्वस्वामी भावेनैव अन्वयात् संबंधी लक्षणायां तु न मानम् इत्यपास्तम्। एतेन अपास्तम्, एतेन अर्थात वृत्तौ एकार्थी भाव प्रतिपादनेन, एकार्थी भावांगीकारेण कस्यचित् आशंका आसीत्, सा आशंका निरस्ता। तस्य आशंका इयमासीत्, भवता उच्यते नामार्थयोः सर्वत्र अभेद संबंधेन अन्वयः भवति, किंतु राजपुरुषः इत्यत्र एकं पदं राजेति पदं, द्वितीयं पदं पुरुषेति पदं, तयोः यौ अर्थौ राजपुरुषौ तयोः परस्परं स्वस्वामी भाव संबंधेन अन्वयो भवति। राजपदार्थस्य राजरूप नामार्थस्य पुरुष रूप नामार्थे स्वस्वामी भाव संबंधेन अन्वयः अनुभूयते। सच संबंधः भेद संबंधः न तु अभेद संबंधः। एवंच राजपुरुषः इत्यत्र तत्पुरुषे द्वयोः नामार्थयोः भेद संबंधेन अन्वयात् अत्रैव व्युत्पत्तेः व्यभिचारः प्रदर्शयितुं शक्यते। तर्हि बहुव्रीहि पर्यन्तम् अनुधावनं किमर्थम्? यदि च मध्ये भवता उच्यते, अत्र यथा नैयायिकाः वदन्ति राजपदस्य राजसंबंधिनी पुरुषे लक्षणा, तत्र लक्षणायां सत्यां राजपुरुषः इत्यत्र राजपदस्य राजप्रातिपदिकस्य, वस्तुतः प्रातिपदिकं राजन् इति, अवशिष्टं राजेति, राजन इति प्रातिपदिकस्य जह, राजन इति प्रातिपदिकस्य जह शक्यार्थः राजपदार्थः स न गृह्यते, अपितु राजन इति प्रातिपदिकस्य राजसंबंधिनी अर्थे पुरुषे लक्षणा अंगीक्रियते। एवंच लक्षणया राजेति प्रातिपदिकं राजसंबंधिनम् अर्थं ब्रूते। तस्य राजसंबंधिनः पुरुष पदार्थे अभेदेन अन्वयः, एवंच राजसंबंधी अभिन्नः पुरुषः इति शाब्दबोधः जायते। सच बोधः इष्टः। एवंच अत्र व्युत्पत्तेः व्यभिचारः नास्ति। तदा उच्यते संबंधी लक्षणायां
मानं नास्तीति कृत्वा राजपदस्य राजसंबंधिनी लक्षणा कर्तुं न शक्यते। अतः अत्र राजपदार्थस्य पुरुषपदार्थे राजरूपनामार्थस्य पुरुषरूपनामार्थे स्वस्वामी भाव संबंधेन अन्वयः इति कृत्वा व्युत्पत्ते व्यभिचारः इति कस्यचित् शंका आसीत्। तस्याः शंका अपि गता निरस्ता। कुतः? अत्रापि एकार्थी भावः, यतो हि तत्पुरुषः समासवृत्तिः, समासवृत्तौ इत्थञ्च राजपुरुषपदे तत्पुरुष समासेऽपि एकार्थी भावस्य अंगीकारात् एकैव उपस्थितिः। अतः अत्रापि व्युत्पत्ते व्यभिचारः नास्ति इत्यनेन तस्य मतमपि निरस्तम्। तदेव अत्र वदति, एतेन राजपुरुषः इत्यादौ व्यभिचारः राजपदार्थ पुरुषपदार्थयोः स्वस्वामी भावेनैव अन्वयात् संबंधी लक्षणायां तु न मानम् इत्यपास्तम्। अग्रे इत्थम् आगतम् इदानीं यत् नामार्थयोर अभेदेव संसर्गः इत्यस्याः व्युत्पत्तेः समासादौ वृत्तौ व्यभिचारः नास्ति। कुतः? व्युत्पत्तिः तत्र प्रवर्तते यत्र पृथक् पृथक् पदार्थौ उपस्थितिर्भवति। समास वृत्तौ एकार्थी भावस्य अंगीकारात् एकैव उपस्थितिः, विशिष्ट पदार्थो उपस्थितिः, पृथक् पदार्थो उपस्थितिर्नास्ति। अतः अर्थद्वयस्य अभावात् तत्र अन्वयः एव नास्ति इति कृत्वा समासे व्युत्पत्ते व्यभिचारः वक्तुं न शक्यते। अतएव पूर्वपक्षी इदानीं तत्र नयति यत्र एकार्थी भावः नास्ति, यत्र वृत्तिर्नास्ति, यत्र एकार्थी भावः वक्तुं न शक्यते, अपितु पृथक् पृथक् पदार्थो उपस्थितिः, तादृशे स्थले व्युत्पत्तेः व्यभिचारं प्रदर्शयति। किं तदस्थलं? तदा वदति निपातस्थले। निपातार्थे अस्याः व्युत्पत्तेः व्यभिचारः वक्तुं शक्यते। तत्र इयं व्युत्पत्तिः व्यभिचरिता। यथा मूले उक्तं नापि निपातार्थे, नापि निपातार्थे इत्यत्र व्यभिचारः इति योजनीयम्। नापि निपातार्थे व्युत्पत्तेः व्यभिचारः, अर्थात् निपातार्थ विषयेपि व्युत्पत्तेः व्यभिचारः नास्ति। कथं व्यभिचार प्रतिपादनं, कथंच समाधानं वैयाकरणैः दीयते तत्सर्वम् इदानीं प्रोच्यते। यद्यपि गतदिनेपि अस्माभिः भणितं, पश्यतु घटश्च इति वाक्यं वर्तते। अत्र प्रातिपदिकद्वयम्, एकं घटेति प्रातिपदिकं, द्वितीयं चेति प्रातिपदिकम्। एवञ्च अत्र प्रातिपदिकद्वयम्, प्रातिपदिकार्थौ द्वौ वर्तेते। एकस्तावत् घट रूपः प्रातिपदिकार्थः, द्वितीयस्तावत् चार्थ रूपः प्रातिपदिकार्थः। उभयोः इदानीम् अन्वयः वक्तव्यः। अत्र टीकायाम् अन्य प्रकारेण अन्वयः प्रदर्शितः। मूले शब्दरत्ने यथा ग्रंथ स्थितिः तथा अन्या वर्तते। अद्य प्रातः काले एकेन अस्माकं छात्रेण टीकां दृष्ट्वा शंकापि कृता आसीत्। तद्विषये प्रातः काले किंचित् मया चर्चापि कृता। तदर्थमेव तेन दूरवाणी कृता। अत्र इदानीं संबद्धः अपि अस्ति दुर्गाप्रसादः। स उक्तवान् गुरुजी टीकायाम् एवं लिखितं, मयापि दृष्टं, बहुधा पाठ्यते अपि। तत्र शब्दरत्न ग्रंथे कथम आपादनम् अस्ति तत् पश्यतु। यथा ग्रंथम् घटश्च इत्यत्र चार्थः समुच्चयः, अर्थात समुच्चयः एकः नामार्थः, घटः इति द्वितीयः नामार्थः। मूल ग्रंथावलोकनेन इदमेव भाति यत् अत्र चार्थस्य समुच्चयस्य घट रूपे नामार्थे अन्वयः। सच अन्वयः स्वघटकत्व संबंधेन, आश्रयत्व संबंधेन, सच संबंधः भेद संबंधः। एवञ्च अत्र द्वयोः नामार्थयोः परस्परं भेद संबंधेन अन्वयात् अस्ति व्युत्पत्ते व्यभिचारः
इति प्रतीयते इति मूले यथा लिखितं पश्यन्तु किं लिखितं घटश्च इत्यादौ समुच्चयस्य घटे भेद संबंधेन अन्वयस्यैव अभावः इति भावः इति तु वस्तुतः उत्तरे दत्तं किन्तु अत्र अनेन किम् आगतं पूर्वपक्षी किम् अंगीकरोति पूर्वपक्षी वदति अत्र चार्थस्य समुच्चयस्य घट रूपे नामार्थे भेद संबंधेन अन्वय इति पूर्वपक्षिणः मतं नैयायिकस्य मतं अस्माकं मते तु चकारस्य पृथक् अर्थ एव नास्ति चकारः वाचकः एव नास्ति चकारस्तावत् द्योतकः एव अतः तत्र पृथक् समुच्चयस्य उपस्थितिरेव नास्ति इति कृत्वा अत्र भेदान्वयः नास्ति अत्रापि एकैव उपस्थितिः एवं उत्तरं दत्तं तत्र घटश्च इत्यत्र चार्थस्य समुच्चयस्य घट रूपे नामार्थे स्वघटकत्व संबंधेन अन्वयात् भवति व्यभिचारः इति पूर्वपक्षः किन्तु यदा निपातस्य वाचकत्वं नास्ति द्योतकत्वम् अस्माभिः अंगीकृतं तदा चार्थस्य समुच्चयस्य घट रूपे अर्थे अन्वयः एव नास्ति अपितु समुच्चयवान घटः इत्यर्थस्तु घट प्रातिपदिकस्यैव अतः एका एव शक्तिः घट प्रातिपदिके या शक्ति समुच्चय विशिष्टं घटं ब्रूते अतः एकैव पदार्थः अत्र परस्परम् अन्वयः नास्ति इति कृत्वा न दूषणम् अत्र टीकाकाराः किं वदन्ति आपादन काले वस्तुतः सिद्धान्ते तु एवमेव बोधः समुच्चयवान घटः इति बोधः यतो हि मंजूषा ग्रन्थः भवद्भिः द्रष्टव्यः अत्र दुर्गा प्रसादः संबद्धः वर्तते तेन उक्तम् आपादन काले वैयाकरणे एवं वक्तुं न शक्यते एवं स्थितिः आसीत् कुतः तत्र यदा वैयाकरणानाम् एष सिद्धान्तः निपातः सर्वदा स्वीयम् अर्थं विशेषणतया एव ब्रवीति अतः समुच्चयः अत्र विशेषणमेव इति तत्र प्रतिपादितं भवेन्नाम आपादनं तु अत्र तावदेव तात्पर्यं वर्तते यत् चकारः यदि वाचकः स्यात् तर्हि चार्थः समुच्चयः घटस्य घट अर्थः उभयोः भेदान्वयः प्रतिपादनीयः तेन अत्र व्यभिचारः अथवा अन्यः प्रकारः एवं वर्तते नैयायिक दृष्ट्या तत्र चकारः समुच्चयः तत्र समुच्चये घटस्य निरूपितत्व संबंधेन अन्वयः एवंच घट निरूपित समुच्चय इति बोधः तत्र समुच्चये घटस्य निरूपितत्व संबंधेन अन्वयात् निरूप्य निरूपक भाव संबंधेन अन्वयात् निरूप्य निरूपक भावस्य भेद संबंधः एवंच अत्र व्यभिचारः इति व्यभिचार शंका कृता किंतु अत्र उच्यते एवं नास्ति तत्र घट प्रातिपदिकेव द्वेधा शक्तिः घटत्वावच्छिन्न घट निरूपिता एका शक्तिः घट निरूपित समुच्चय निरूपिता अपरा शक्तिः तत्र चकारादि पदम विना घट प्रातिपदिकं केवलं घटार्थं ब्रूते किंतु चकारादि पद संविभ्यारे घट प्रातिपदिके घट निरूपित समुच्चयार्थ निरूपिता या शक्तिः सा शक्तिः उद्बुद्धा भवति एवंच सा शक्तिः एका एव शक्तिः घट निरूपित समुच्चयम् अर्थं ब्रूते एवंच तादृशस्य अर्थस्य एकेनैव प्रातिपदिकेन एकया एव शक्त्या बोधात् तत्र पृथक् पृथक् पदार्थो उपस्थितिर्नास्ति एवंच तत्र व्युत्पत्तेः व्यभिचारः वक्तुं न शक्यते इति समाधानं दत्तम् अस्तु अन्यः अपि उपसर्गातिरिक्त निपातानां द्योत सब पक्षः अग्रे आगच्छति स्वीकारः इति अग्रे दीयते अग्रे दीयते स एव पक्षः आगच्छति तदेव उच्यते द्योतकता इति घट निरूपित समुच्चयत्वावच्छिन्नार्थ निरूपिता शक्तिः यत्र उक्ता
किन्तु द्योत्यत्वं यदा स्वीक्रियते तदा समुच्चयस्य तु विशेषणत्वमिति कृत्वा समुच्चय निरूपित घटत्वावच्छिन्नार्थ निरूपितासक्ति एवं एवं प्रतीयते। सत्यम्, एवमेव प्रतीयते। यदा तु तत्र वैयाकरणरीत्या पश्यामश्चेत् तत्र समुच्चयवान् घटः इत्येव प्रतीतिः। तत्र घटः पटश्च इत्यत्र यथा पूर्णं वाक्यं भवति तदा चार्थः समुच्चयः, समुच्चयः विशेषणतया घटे प्रतीयते। अतः अत्र एवं भवति पटः समुच्चयवान् घटः। इदानीं समुच्चयः कस्य इति जिज्ञासायां तत्र पश्चात् पटस्य प्रतियोगितया अन्वयः। तत्र शाब्दबोध विषयः नास्ति। शाब्दबोध विषयस्तावत् यथा घटं पटं च पश्यामः इति वाक्यं वर्तते। अत्र वाक्ये घटं समुच्चयवन्तं पटं च पश्यामः। इदानीं कस्य समुच्चयः तदा अर्थतः तत्र घटस्य निरूपितत्व संबंधेन मानसबोधः जायते। अवगतम्? किन्तु शब्दतस्तु तत्र तावन मात्रं बोधः। अन्यथा किं भवेत्? यदि भवता पूर्वमेव घटस्य निरूपितत्व संबंधेन समुच्चये अन्वयः क्रियते समुच्चयस्य पटे, तदा दर्शन क्रिया निरूपितं कर्मत्वं केवलं पटे स्यात्, घटे न स्यात्। अतः घटस्य पटस्य उभयस्यापि पूर्वं क्रियायाम् अन्वयः, अर्थात घटं पश्य पटं पश्य। पटं कीदृशं? समुच्चयवन्तं पटं पश्य अथ च घटं पश्य। समुच्चयश्च किं निरूपितः इत्याकांक्षायां घट निरूपितः समुच्चयः इति मानसबोधः पश्चात् जायते। अयं विषयः निपातार्थ निरूपणे मंजूषायां निरूपितः, ततः एव अयं विषयः भवद्भिः द्रष्टव्यः। अस्तु, घटपदेनैव विशिष्टस्य उपस्थितिरिति तत्र अन्वयस्यैव अभावः इति भावः। इदानीं निपातानां द्योतकत्वम् अर्थात च इत्यस्य समुच्चयः अर्थः नास्ति, अर्थात वाच्यार्थः नास्ति। समुच्चयः अपि घट शब्दस्यैव वाच्यार्थः, अर्थात समुच्चय विशिष्टः जः घटः एक पदार्थः सः घटपदवाच्यः। चकारः तत्र द्योतकः, अतः अत्र पदार्थद्वयं नास्ति इति कृत्वा व्युत्पत्तेः व्यभिचारः नास्ति। किन्तु निपातानां वाचकत्वमिव अंगीक्रियताम् अन्वयस्तु कर्तुं शक्यते। यथा इदानीं केनापि उक्तं निपाता तृक्तयोः नामार्थयोः इति संकोचः कर्तुं शक्यते। तदा निपातानां द्योतकत्वं कथं? वाचकत्वमेव अस्ति। तदा उत्तरयति भो निपातानां द्योतकत्वम् अंगीकार्यम्। किमर्थम् अंगीकार्यम्? तत्र एकः प्रयोगः भवति, अनुभूयते सुखम्, उपास्यते गुरुः, साक्षात् क्रियते गुरुः इत्यत्र सर्वेषु स्थलेषु कर्मणि लकारः दृश्यते। पश्यतु, अनुभूयते सुखम् इत्यत्र धातु संज्ञा भू इत्यस्य भवति। तत्र भू धातुः यदि अकर्मकः तदा अकर्मकात् धातोः कर्मणि लकारः भवितुं नार्हति इति विषयः सर्वैः ज्ञायते। लह कर्मणि च भावे चा कर्मकेभ्यः इति सूत्रात् सकर्मकेभ्यः धातुभ्यः लकाराः कर्तरि कर्मणि भवन्ति, अकर्मकेभ्यः धातुभ्यः लकाराः कर्तरि भावे च भवन्ति इति विषयः तत्र निरूपितः। आहत्य किं जातम्? यदि धातुः अकर्मकः तस्मात् अकर्मकात् धातोः भावे कर्तरि वा लकारः भवितुम् अर्हति। हेलो, बीच में मत बोलिए आप लोग भाई, कौन बोल रहा है? यदि धातुः सकर्मकः तदा तस्मात् सकर्मकात् धातोः कर्मणि कर्तरि च लकाराः भवन्ति इति स्थितिः वर्तते। तत्र भू धातुः यदा सत्ता रूपे अर्थे भवति तदा अयं भू धातुः अकर्मकः। अतः अस्मात् अकर्मकात् धातोः भावे कर्तरि वा लकाराः भवन्ति। अतएव भवति अथवा भूयते इति प्रयोगः। यदा
भू धातु सकर्मकः तदा कर्मणि लकारः जायते। इदानीं तत्र अनुपूर्वकः यदा भू धातुः तस्मात् भू धातुः कर्मणि लकारः वक्तव्यः। तत्र धातूनां सकर्मकत्वम् अकर्मकत्वं च अर्थम आदाय भवति। कस्मिंश्चित् अर्थ विशेषे स धातु अकर्मकः सनपि अर्थ विशेषे सकर्मकः भवति। यथा नदी बहति, अत्र स्यन्दने अर्थे वह धातु अकर्मकः, किंतु भारम बहति प्रापणे अर्थे सकर्मकः। अतः अर्थभेदेन एकस्यैव धातोः सकर्मकत्वम् अकर्मकत्वम् उभयं भवति। इदानीं भू धातोः नैके अर्थाः भवन्ति। भवद्भिः सर्वैः इदं पठितं धातूनाम् अनेकार्थत्वम्। तत्र भू धातुः यदा सत्ता रूपे अर्थे तदा कर्मकः, यदा उत्पत्ति रूपे अर्थे तदापि अकर्मकः, यदा अन्येषु अर्थेषु भवति तदा सकर्मकः अपि। यथा यदा भू धातु अनुभवानुकूल व्यापारे अर्थे वर्तते तदा अयं धातु सकर्मकः। किंतु भू धातुः अर्थात् किम् आयातम्? एकस्मिन् एव धातौ नाना शक्तयः लसन्ति। काचित् शक्तिः तत्र सत्ता रूपम अर्थम ब्रूते, काचित् शक्तिः पराभव रूपम अर्थम ब्रूते, काचित् शक्ति जनन रूपम अर्थम ब्रूते, काचित् शक्तिः तत्र अनुभवानुकूल व्यापारम ब्रूते। तत्र एकस्मिन् भू धातौ अनेकाः शक्तयः सन्ति, किंतु सर्वासां शक्तीनाम् एक कालावच्छेदेन यौगपद्येन संस्कारः न जायते। सा शक्तिः एक कालावच्छेदेन सहैव उद्बुद्धा न भवति। एवं स्थितिः। तत्र उद्बोधकः कश्चन अपेक्षते। यदा तत्र भू धातुः संविभ्यारितः अनुरिति निपातः भवति तदा अनुभवानुकूल व्यापारार्थ निरूपिता शक्तिः अस्माभिः ज्ञायते, एवञ्च अनुभवस्य बोधः जायते। यदा च परा इत्यस्य संविभ्यारः तदा पराभवार्थ निरूपिता शक्तिः अवबुध्यते, एवञ्च तेनैव धातुना पराभवस्य बोधः। एवं स्थितिः वर्तते। अर्थात उपसर्ग बलात् धातूनाम् अर्थभेदः। अर्थभेदः नाम तस्य अभिप्रायः कः? तत्र तत्तद् उपसर्ग बलेन सा सा शक्तिः उद्बुध्यते, अतः सा सा शक्तिः अर्थ विशेषं बोधयति। पश्यतु, इदानीं यदा अनु इत्यस्य संविभ्यारः तदा भू इत्यत्र वर्तमाना या अनादि शक्तिः अनुभवार्थ निरूपिता शक्तिः सा शक्तिः उद्बुद्धा। तया शक्त्या अनुभवस्य अर्थस्य बोधः जायते। अर्थात प्रकृते भू धातुः अनुभवानुकूल व्यापारवाचकः। यदा अनुभवानुकूल व्यापारवाचकत्वं भू धातौ तदा सकर्मकत्वम् आगतम्। कुतः? अनुभवस्तावत् विषयता संबंधेन घटादि विषये तिष्ठति, तदनुकूलः व्यापारः आत्मनि तिष्ठति, देवदत्ते तिष्ठति। अतः धात्वर्थ फल व्यधिकरण व्यापार वाचकत्वेन अनुभवार्थमादाय भू धातु सकर्मकः। यद्यपि अनुभवः आत्मनि अपि तिष्ठति, किंतु ज्ञानार्थक धातु योगे फलतावच्छेद का संबंध विषयता संबंध। अतः विषयता संबंधेन अनुभव रूपम फलम घटादौ विषये तिष्ठति। तदनुकूलः व्यापारः देवदत्ते कर्तरि तिष्ठति। अतः फल व्यापारयोः वैयधिकरण्यात् इदानीं भू धातुः अनुभवे अर्थे सकर्मकः। अनुभवानुकूल व्यापारवाचकत्वेन भू धातु सकर्मकः भवति। तस्मात् सकर्मकात् भू धातोः कर्मणि लकारे कृते भूयते इति रूपं भवति। पुनः श्रोतॄणां बोधाय वक्त्रा तत्र अनु इति उपसर्गः योज्यते। एवञ्च प्रयोग काले
अनुभूयते इति रूपं श्रूयते। इयमत्र स्थितिः। इदानीं यदि निपातस्य वाचकत्वम् अंगीक्रियते तदा यम अनुभव रूपम अर्थम आदाय भूधातुः सकर्मकः स अर्थः सो अर्थः तत्र अनु इति निपातस्य। अतः यदि अनु इति वाचकः स्यात् अनुभवार्थस्य तदा अनुभवार्थ रूपम अर्थम आदाय भूधातोः सकर्मकत्वं न स्यात्। सकर्मकत्वाभावे अनुभूयते सुखमित्यत्र भूधातोः कर्मणि लकार सिद्धिर्न स्यात्। कुतः धातुरेव प्रकृतिः लकाराणां न तु उपसर्ग विशिष्टः भू इति धातुः। यद्यपि अनुभवस्य प्रतीतिः अनुना जायते जायतां किन्तु अनुभवार्थम आदाय भूधातोः सकर्मकत्वं न स्यात्। तथा सति कर्मणि लकार सिद्धिर्न स्यात् इति वैयाकरणाः वदन्ति। अतः अनुभूयते सुखम इत्यादिषु भूधातोः अनुभवार्थम आदाय सकर्मकत्वं संपाद्य कर्मणि लकार सिद्ध्यर्थम अत्र निपातानां द्योतकत्वम् आवश्यकं न तु वाचकत्वम्। यद्यपि नैयायिकाः वदन्ति भो यदि तत्फलं तर्हि उपसर्गाणां द्योतकत्वम् अस्तु किन्तु उपसर्गातिरिक्तानां निपातानां वाचकत्वमेव अस्तु तदा उच्यते वैयाकरणैः केषाञ्चित् निपातानां द्योतकत्वं केषाञ्चित् निपातानां वाचकत्वम् इति अर्धजरतीयत्वम् आगच्छति। तस्मात् निपातत्वावच्छेदेन सर्वेषां निपातानां द्योतकत्वम् अंगीक्रियताम् इति वैयाकरण सिद्धान्तः। मध्ये कश्चन ब्रूते भो मध्ये वार्ता न विधेया म्यूट क्रियताम् एवं तदेव वदति इदानीम्। अतएव तत्र द्योतकत्वं वाचकत्वम् इति उभयं स्वीक्रियते इति उक्तम् उद्योते। वैयाकरणानां मते तस्य को अभिप्रायः? द्योतकत्वम् अंगीक्रियते चेत् सर्वेषां द्योतकत्वमेव अंगीक्रियताम्, वाचकत्वम् अंगीक्रियते चेत् वाचकत्वमेव अंगीक्रियताम्, किन्तु अर्धजरतीयत्वं न युक्तं। तत्र वाक्यपदीय ध्वनिः नागच्छति। इदानीं श्रूयते अस्मिन्? श्रूयते। एवमस्ति। तत्र वैयाकरणानाम् आग्रहः नास्ति कि कुत्र आग्रहः केषाञ्चित् निपातानां द्योतकत्वं केषाञ्चित् निपातानां वाचकत्वं यद् प्रतिपादितं नैयायिकैः तन्न युक्तं। सर्वेषां निपातानां निपातत्वावच्छेदेन द्योतकत्वं वाचकत्वं वा अंगीक्रियताम्, अर्धजरतीयत्वं न युक्तम्। अयं विषयः वस्तुतः वाक्यपदीये महान् विचारितः। कथं सर्वेषां वाचकत्वं कथं सर्वेषां वा द्योतकत्वं किन्तु केषाञ्चित् द्योतकत्वं केषाञ्चित् वाचकत्वम् इति न युक्तम्। अयं महान् प्रपञ्चः एकः ग्रन्थः उच्यते मया। तत्र शोधग्रन्थः अस्ति तेषां राम मनोहर मिश्र गुरुवर्याणां शोधकार्यं। तत्रापि नामार्थ निपातार्थ निरूपणे अयं विषयः तैः सम्यक्तया सुस्पष्टतया प्रतिपादितः। ततः भवद्भिः अवगन्तव्यः। अवगतम्? वदतु। हेलो। तत्र तु उद्योते निपातानां द्योतकत्वं च वाक्यपदीये निर्णीतम् इत्युक्तं खलु? उभयथापि अस्ति। तदेव मया उक्तं। वाचकत्व पक्षोऽपि अस्ति। सपक्षः महान्। चकारेण समुच्चयः इति अतएव अव्ययं विभक्ति इत्यत्र नागेशः वदति वाचकत्वं द्योतकत्वम् उभयमपि अङ्गीकर्तव्यम् इति। अङ्गीकर्तव्यम्। स विषयः तत्र द्रष्टव्यः। इदानीं प्रकृते यः विषयः अस्ति स उच्यते। अस्तु। अतएव अनुभूयते इत्यादौ सकर्मकत्वम् अथवा यथा भवद्भिः उच्यते यैस्तावत् निपातानां वाचकत्वम् अंगीक्रियते। किम् अंगीक्रियते? हेलो। निपातातिरिक्त नामार्थयोः अभेद संसर्ग एवेति व्युत्पत्तिः। व्युत्पत्तेः स्वरूपं किमुच्यते? निपातातिरिक्त नामार्थयोः अभेद संसर्ग एव। इदानीं निपातार्थेन साकं नामार्थस्य यदि भेदान्वयः भवति तदापि व्युत्पत्तेः व्यभिचारः वक्तुं न शक्यते। यतोहि निपातातिरिक्तत्वम् इति विशेषणम् अस्माभिः दत्तम्। द्रोणो व्रीहि इत्यत्र निपात पदं नास्ति। अत्र भवता यदि प्रातिपदिकार्थे प्रथमा क्रियते तदा द्रोण प्रातिपदिकार्थस्य
ब्रीहि प्रातिपदिकार्थे अभेदान्वयः स्यात् स च अन्वयः न युक्तः इति कृत्वा अत्र परिमाणार्थे प्रथमा विधेया अन्ते इदमेव आगतम्। तत्र यत्र निपातः भवति घटश्च इत्यादि स्थलेषु तत्र निपातानां वाचकत्व पक्षे निपातार्थेन साकम् अन्यस्य नामार्थस्य भेदान्वयः अंगीक्रियते। तदा निपातातिरिक्त नामार्थयोः अभेदान्वयः तत्र निपातातिरिक्तत्वमिति विशेषणं दीयते तैः। तदेव उच्यते इदानीं निपातातिरिक्तत्वेन विशेषणाद् अदोषः इत्यन्ये। इदानीं मूले उक्तमासीत् न च सिद्धान्ते प्रकृति प्रत्यार्थयोः अभेदान्वयः न क्वापि दृष्टः इति पूर्वपक्षः। किं कृतमासीत्? द्रोणो ब्रीहि इति वाक्ये द्रोण प्रातिपदिकात् परिमाण विशेषवाचकात् परिमाण सामान्ये अर्थे प्रथमा कृता आसीत्। तत्र सुप्रत्यार्थे परिमाणे प्रकृत्यर्थस्य द्रोणस्य अभेदान्वयः कृतः। एवंच द्रोणाभिन्नं यत् परिमाणम् इति बोधः। तत्र आक्षेपः आसीत् यद्यपि एवं सम्यक् अस्ति अर्थे क्लेशः नास्ति किन्तु प्रकृत्यर्थ प्रत्यार्थयोः क्वापि अभेदान्वयः न दृष्टः। कथं भवता अत्र प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः क्रियते? तदा मूले उत्तरं दत्तं देवतार्थक तद्धित स्थले इत्यत्रापि प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः कर्तुं शक्यते, क्लेशः नास्ति। तत्र देवतार्थक तद्धित स्थले कथं भवति, केन प्रकारेण भवति, इदं सर्वं वक्ति इदानीं शब्दरत्नकारः को अभिप्रायः। तत्र सास्य देवता इति सूत्रम् यथा भवद्भिः ज्ञायते तद्धिते प्रथमतः उपात्तं यत् भवति तस्मादेव तद्धित प्रत्ययः जायते। यथा तस्य अपत्यं तस्य इति षष्ठ्यन्तं तस्मात् तद्धित प्रत्ययः भवति। यथा दशरथस्य अपत्यं दासरथिः तद्वत् प्रकृतेऽपि सास्य देवता सा इति प्रथमम् उपात्तं प्रथमान्तम्। अतः प्रथमान्तात् सुबन्तात् अस्य देवता इत्यर्थे अण प्रत्ययः भवति। इदानीम् इन्द्रो देवता अस्य, अत्र इन्द्रसु इति प्रथमान्तात् सुबन्तात् अस्य द्रव्यस्य देवता इत्यर्थे अण प्रत्ययः संजातः। अनन्तरं तद्धितान् तत्त्वात् प्रातिपदिक संज्ञा अन्यत् सर्वं कार्यं भवति। अन्ते अवशिष्यते इन्द्र अ वृद्ध्यादिकं कार्यं लोपादिकं कार्यं विधाय ऐन्द्रमिति रूपं भवति। अस्माकं तु अत्र प्रकृतिः इन्द्र शब्दः, प्रत्ययः अ इति, प्रकृत्यर्थः इन्द्र पदार्थः देवता विशेषः, प्रत्यार्थः देवता संबंधी द्रव्यम्। तत्र प्रत्यार्थैक देशे देवतायां प्रकृत्यर्थस्य इन्द्रस्य अभेदान्वयः मीमांसकैः अंगीक्रियते। एवंच इन्द्राभिन्न देवता संबंधी द्रव्यम् इति अर्थबोधः जायते। एवंच प्रकृत्यर्थ प्रत्यार्थयोः अत्र अभेदान्वयः भवति। एकः प्रकारः यदा अणपदस्य विशिष्टे अर्थे शक्ति अंगीक्रियते, द्रव्य विशिष्ट देवता विशिष्टे द्रव्ये, किंतु अस्मिन् प्रकारे पदार्थैक देशान्वयः भवति। कुतः अणशक्ति तदा देवता पदार्थः पदार्थैक देशः, तत्र प्रकृत्यर्थस्य पदार्थस्य अन्वयः क्रियते, तदा पदार्थः पदार्थेन अन्वेति न तु पदार्थैक देशेन इति न्याय विरोधः स्यात्। अतः अत्र एवं वदन्ति ते अणपदस्य खंड शक्तिः अंगीक्रियतां देवतायां द्रव्ये च। इदानीं पदार्थत्रयम्, एकस्तावत् पदार्थः प्रकृत्यर्थः, प्रत्यार्थद्वयं जातं, तत्र पदार्थद्वयं, तत्र देवता सामान्यं द्रव्यं च। तत्र प्रकृत्यर्थस्य इन्द्र पदार्थस्य अण पदार्थे देवतायाम् अभेदेन अन्वयः। तत्र अण पदार्थस्य देवतायाः उद्देश्य विधेय भाव संबंधेन द्रव्ये अन्वयः। एवंच इन्द्राभिन्न देवतोद्देश्यकं द्रव्यम् ऐन्द्रम् इति पदात् बोधः जायते। एवं परस्परम् अभेदान्वयः दृष्टः। अतः यद् भवता आशंकितं क्वापि प्रकृत्यर्थ प्रत्यार्थयोः
अभेदान्वयः नास्ति तदा कथं द्रोणो ब्रीहि इत्यत्र द्रोणः इत्यत्र प्रकृत्यर्थ प्रत्यार्थयो अभेदान्वयः इति शंका व्यपगता। कुतः मीमांसकनये ऐन्द्रम हविः इत्यादौ देवतार्थक तद्धितस्थले प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः दृष्टः वर्तते इति दीक्षितस्य मतम्। तन्मतं न युक्तं। प्रणमामि वैति सुब्रह्मण्यः वदामि। तर्हि सूत्रात् तावत् प्रत्ययानाम् अर्थद्वये शक्तिग्रहः न जायते खलु? कथं न जायते? अपत्यार्थे एव अण्प्रत्ययः अथवा सा अस्य देवता इत्यर्थे एव खलु? हो, तत्र अस्य देवता इति पदद्वयमस्ति। अतः अस्य एतत्पदेन द्रव्यमेव ग्राह्यः, अर्थात तत्र द्रव्य संबंधी देवता। तत्र वृत्तौ तु देवता विशिष्टं द्रव्यम् इति बोधः, किन्तु तत्र सर्वम् अस्ति, अस्य इत्यपि अस्ति, देवतापि अस्ति। अतः इदानीं वस्तुतः खंड शक्ति अंगीकारजा विशिष्टे शक्ति वा अंगीकारजा इत्येव तत्र तात्पर्यम्। तत्र केचन वदन्ति विशिष्टे शक्तिः, तदा न्याय विरोधः। अतः मास्तु विरोधः इति कृत्वा खंड शक्ति एव अंगीक्रियतां, शाब्दबोधस्तु सैव जायते, शाब्दबोधे विप्रतिपत्तिः वैपरीत्यं न भवति इति कृत्वा न्यायस्यापि रक्षणम्। अवगतम्? तत्र भाट्टकारिका वर्तते, आमिच्छां देवतायुक्तां वदति। पश्यतु, अतः देवता संबंधी आमिच्छा अर्थात द्रव्यम् एष तद्धितः वदति। तत्र तद्धितार्थे प्रत्यार्थे देवतायां प्रकृत्यर्थस्य इन्द्रादेः अभेदान्वयः वर्तते। अवगतम्? इति मूले प्रोक्तम्। इदानीं शब्दरत्नकारः वदति तत्र मीमांसक मते इति शेषः। यह विषयः भट्टोजि दीक्षितेन प्रदर्शितः स विषयः मन मते न भवति। दीक्षितेन प्रोक्तं देवतार्थक तद्धित स्थले प्रकृत्यर्थस्य प्रत्यार्थ देवतायाम् अभेदान्वयः दृष्टः इति प्रोक्तम्। किन्तु शब्दरत्नकारः वदति भो, यथा समास वृत्तिः तथैव तद्धितोपि वृत्तिरेव। यथा समासे एकार्थी भावः तथैव तद्धितान्त पदेपि एकार्थी भावः। तत्र औपगवः इत्यत्र औपगव पदेन उपगु विशिष्टा अपत्यस्य अर्थस्य विशिष्टस्य उपस्थितिः, न तु उपगु पदार्थस्य पृथग् उपस्थितिः। अपत्यस्य पृथग् उपस्थितिरिति नास्ति। तथैव ऐन्द्रमिति उच्यमाने इंद्राभिन्न देवता संबंधी द्रव्यं विशिष्टः एव अर्थः उपस्थाप्यते। तत्र पृथक् पृथक् अर्थो उपस्थितिर्नास्ति, अतः तत्र अन्वयः एव नास्ति। अतः तादृशे तद्धितस्थले प्रकृति प्रत्यार्थयोः अभेदान्वय प्रतिपादनं नैव युक्तम्। अन्वयः तत्र भवेत् यत्र प्रकृत्यर्थस्य पृथग् उपस्थितिः, प्रत्यार्थस्य पृथग् उपस्थितिः। ऐन्द्रम इत्यादिषु तद्धितेषु एकार्थी भावांगीकारात् तत्र पृथक् पृथग् उपस्थितिरेव नास्ति। तत्र एकैव अर्थो उपस्थितिः, तत्र अन्वयः एव नास्ति। अतः प्रकृत्यर्थ प्रत्यार्थयोः यस्तावत् अभेदः प्रदर्शितः स च अभेदान्वयः मनमते नास्ति। एकार्थी भाववादीनां वैयाकरणानां मते न संभवति, अपितु कस्य मते संभवति इदम्? इदं तु अस्माकं मीमांसकानां मते विपेक्षावादीनां मते संभवति, न तु एकार्थी भाववादीनां वैयाकरणानां मते। तदेव वदति इदानीम्। आमिच्छां देवतायुक्तां वदत्येवै स तद्धितः इति मीमांसक मते इति शेषः। एकार्थी भाववादीनाम् अस्माकं तु विशिष्टो उपस्थित्या तत्रापि ईदृशान्वयो दुर्लभः एव। इदानीं विषयः समाप्यते, सर्वोऽपि विषयः इदानीं शनैः शनैः गच्छति। इदानीं एतावत् पर्यन्तं किम् अधीतं? दीक्षित मते द्रोणो ब्रीहि इति वाक्यं वर्तते। अस्मात् वाक्यात् यादृशः शाब्दबोधः इष्टः स शाब्दबोधः तदा एव समुत्पद्यते यदा द्रोण प्रातिपदिकात्
परिमाणे अर्थे प्रथमा विधीयते। प्रातिपदिकार्थे यदि प्रथमा विधीयते तदा द्रोण रूप प्रातिपदिकार्थस्य व्रीहि रूप प्रातिपदिकार्थे अभेदेन अन्वयात् द्रोणाभिन्नः व्रीहि इति अनिष्टः शाब्दबोधः प्रसज्येत। तस्मिन्नेव प्रसंगे नामार्थयोर अभेदेव संसर्गः इयं व्युत्पत्तिः विस्तरेण विचारिता। अस्याः व्युत्पत्तेः क्वापि व्यभिचारः अस्ति न वा अयं विचारः कृतः। अन्ते इदमेव आगतम् अस्याः व्युत्पत्तेः क्वापि व्यभिचारः नास्ति। अतः द्रोणः व्रीहि इत्यत्र प्रातिपदिकार्थे प्रथमा नैव विधेया। तथा सति प्रातिपदिकार्थे प्रथमायां सत्यां तत्र अभेदान्वयः तत्र अवश्यं स्यात्। सच अन्वयः नेष्टः इति कृत्वा परिच्छेद्य परिच्छेदक भाव संबंधस्य भानाय परिमाणार्थे प्रथमा कर्तव्या इति दीक्षित मतं प्रतिपादितम्। इदानीं प्रतिपादिते दीक्षित मते यानि खलु दूषणानि समुपस्थितानि तेषां दूषणानां यथाक्रमं समाधानं प्रदीयते। पश्यतु, एकः प्रश्नः इदानीम् आगतः। यदि द्रोण पदार्थस्य परिच्छेद्य परिच्छेदक भाव रूप भेद संबंधेन व्रीहि पदार्थे अन्वयः क्रियते दीक्षित मते तदा द्रोणो व्रीहिम आने इति वाक्यस्य प्रामाण्यापत्तिः अयमपि प्रयोगः स्यात्। कुतः भवद्भिः सर्वैः प्रायेण व्युत्पत्तिवाद ग्रंथः किंचित किंचित अवश्यमेव पठितः, अथवा व्युत्पत्तिवाद ग्रंथम अनधीत्यापि अयं विषयः अस्माभिः सर्वैः किंचित किंचित ज्ञायतेव। भवन्तः सर्वे जानन्ति यत्र सामानाधिकरण्यं तत्र समान विभक्तिकत्वं कारणं भवति। यथा नीलः घटः इत्यत्र अभेदान्वयः सामानाधिकरण्यं वर्तते नीलघटयोः। अत्र अतः सर्वदा समान विभक्तिकत्वम् अर्थात नीलः घटः, नीलौ घटौ, नीलाः घटाः विशेष्यवाचके पदे या विभक्तिः यल्लिंगम यद्वचनम तदेव प्रायेण विशेषणवाचके पदे जायते। प्रायेण इत्युक्तम्। क्वचित् क्वचित् लिंगस्य वचनस्य विपरिणामः अस्ति, तस्य अन्यद् कारणं, तत्र वयं न गच्छामः। किन्तु इदं सत्यं यत् समान विभक्तिकत्वं सर्वत्र भवति यत्र अभेदान्वयः। यथा नीलः घटः नीलं घटमाने नीलेन घटेन नीलाय घटाय एवं न भवति। घटम इत्यत्र द्वितीया नीलः इत्यत्र प्रथमा एवं प्रयोगः क्रियते चेत् सब प्रयोगः असाधु। अतएव नीलः घटमाने इति प्रयोगो न भवति, नीलं घटमाने इति प्रयोगः। किन्तु यत्र सामानाधिकरण्येन अभेदेन अन्वयः नास्ति अपितु भेद संबंधेन अन्वयः, तत्र विशेषण विशेष्यवाचक पदयोः समान वचनकत्वं नेष्यते, समान विभक्तिकत्वं नेष्यते। समान वचनकत्वम् इत्यस्य स्थाने समान विभक्तिकत्वं न भवति। यथा पश्यतु, राज्ञः पुरुषः, अत्र राजपदार्थस्य पुरुष पदार्थे स्वस्वामी भाव संबंधेन अन्वयः। अतः राज्ञः इत्यत्र षष्ठी, पुरुषः इत्यत्र प्रथमा समान विभक्तिकत्वं नास्ति। पुरुषः इत्यत्र भिन्ना भिन्ना विभक्तिर्भवति, किन्तु राज्ञः इत्यत्र षष्ठी एव। यथा राज्ञः पुरुषः गच्छति, राज्ञः पुरुषम् आने, राज्ञं पुरुषं पश्य इत्यत्र भवति। राज्ञः पुरुषेण कृतं, राज्ञः पुरुषाय इदं देहि, तत्र विशेष्ये विभक्ति परिवर्तनं भवति, विशेषणे न भवति। यतो यत्र सामानाधिकरण्यं नास्ति, अतः समान वचनकत्वं कारणं नास्ति। तथैव द्रोणो व्रीहि इत्यत्र द्रोण पदार्थस्य प्रत्यार्थ द्वारा व्रीहि पदार्थे अस्माभिः परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः कृतः। यदि परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः कृतः तदा अयं संबंधः भेद संबंधः।
अतः अत्र समान विभक्तिकत्वं कारणं नास्ति। यदि समान विभक्तिकत्वं कारणं नास्ति तर्हि यथा राज्ञः पुरुषमान इति प्रयोगः तथैव द्रोणः व्रीहिम् आने इत्यपि प्रयोगः स्यात् दीक्षित मते। यतो हि दीक्षित मते द्रोण व्रीहि पदार्थयोः सामानाधिकरण्यं नास्ति, अभेदान्वयो नास्ति। यदि अभेदान्वयो नास्ति तर्हि अत्र द्रोणः व्रीहिम् आने इति प्रयोगापत्तिः अयं प्रयोगः न भवति। कथं न भवति? तदा उत्तरं ददाति वस्तुतः इदं दूषणम् अस्ति, किन्तु एतस्य दोषस्य समाधाने अन्यत् किञ्चित् वक्तुं न शक्यते। अतः अनभिधानस्य आश्रयणम् इदानीं गृहीतम्। ग्रन्थकारः वदति द्रोणो व्रीहिमाने इति प्रयोगः इत्यादयः प्रयोगाः न भवन्ति। कथं न भवन्ति? अनभिधानात्। अर्थात् अनेन ग्रंथेन इदं भाति। माताजी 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 बोलिए। इस ग्रंथ से ये लगता है माताजी कि द्रोणो व्रीहि केवल प्रथमांत में ही प्रयोग होता है। ये हिंदी में इसलिए बता रहा हूं कि लोग समझ जाएं। इसलिए होता है ये प्रयोग उस समय का है जब केवल व्रीहि का मान बतलाना कि एक द्रोण व्रीहि है, तभी ये प्रयोग होता है। द्रोण से नापा गया धान लाओ या धान को देखो या धान के द्वारा करो, अस्मिन् अर्थे इदम वाक्यम न प्रयुज्यते तदा पृथक पृथक एव प्रयोगः स्यात् व्रीहिणा तत्र 10 सेर चावल लिया हो तो क्या बोलेंगे? तदा तु तथा विधम वाक्यम स्यात् यथा अत्रापि द्रोणेन परिमितं व्रीहिमाने द्रोण परिच्छिन्नं व्रीहिमाने द्रोणः व्रीहि इति वाक्यम द्रोणम द्रोणोवन्ति अनभिधाना इत्यादि योजितम्। नहीं लग तो यही रहा ग्रंथ से। मैंने जो अभी तक इसमें अनुभव किया है इसीलिए दीक्षित का मत उटपटांग है, ठीक लगता नहीं है। इसीलिए जो है ना ऐसे ऐसे जगहों पर आके रुकता है आदमी। व्रीहिम जब बोलेंगे अब इसमें माताजी प्रमाण क्या है कि द्रोणो व्रीहि अस्ति प्रयोग करो, द्रोणो व्रीहि माने की जगह आप दूसरा ही परिवर्तन करना होगा। माने प्रथमा से वो परिवार अर्थ नहीं आएगा। व्रीहि माने जब कहेंगे तब क्या बोलेंगे? द्रोण तब द्रोण परिच्छिन्नम व्रीहि माने, अच्छा द्रोण परिमितम व्रीहि माने ऐसा प्रयोग करिए। माने अभेदान्वय करके करिए, ऐसा पद प्रयोग करिए जिससे अभेदान्वय हो। इसके लिए तो उस समय का तत्काल का लोक प्रमाण, उस समय के वाक्य ढूंढना पड़ेंगे। मुझे तो यही लगता है, बाकी और आप लोग देखिए जो हमने देखा, क्योंकि इन्होंने केवल व्रीहिम आने इतना ही नहीं कहा, इति नहीं कहा, इत्यादि लिखा। पंक्ति देखिए, द्रोणो व्रीहिम आने इत्यादि तु अनभिधानात्न। तो इत्यादि पद देने से यही लगता है कि ये सब प्रयोग नहीं होते हैं, हमें जहां तक लगा। गुरुजी हाँ द्रोणं व्रीहिमाने द्रोणेन व्रीहिणा इत्येवं प्रकारेण प्रयोगाः वक्तुं शक्नुवन्ति। एवं तत्र आदिना गुरुजी खारी व्रीहिम इत्येवं प्रकारेण निषेधः कृतः। तो करो ना, ये भी कर सकते हो, कोई बात नहीं उससे। लेकिन नहीं, उससे देखो वो बतलाने में तात्पर्य नहीं है। यहाँ तो जो परिमाण अर्थ में प्रथमा करके जो इस तरह का प्रयोग है उसके लिए विपरीत विभक्ति में बतलाने में तात्पर्य है। आप नारी बदल दो, उससे क्या फर्क पड़ता है? नहीं होता, नहीं करना है। हाँ, द्रोणेन व्रीहिणा प्रयोग कर सकते हो, लेकिन अभिधा के द्वारा नहीं कर सकते हो। हाँ, लक्षणा के द्वारा है। तब तक यही लगता है इस ग्रंथ से, क्योंकि देखिए ये पढ़ते समय मैं भी पढ़ा, लेकिन धीरे धीरे पढ़ाते पढ़ाते जो ग्रंथों से अनुभव हो रहा है वो बता रहा। और यदि कोई अभिप्राय होता है तो आप लोग खोजिए। मुझे तो यही लगता है कि बाकी कहीं प्रयोग इस तरह के मिलते नहीं। ठीक है, और ये प्रयोग होगा तो इष्ट ही है। बात समझ में आई? आदि से विरुद्ध विभक्ति को बिल्कुल बिल्कुल। द्रोणो व्रीहिमाने इत्यादि तु अनभिधानात्म। अब एक प्रयोग आया सर्पि कुडवम। इदानीं किं वदति भवता अत्र द्रोण प्रातिपदिकात् परिमाणे अर्थ प्रत्यार्थस्य व्रीहि पदार्थे अन्वयः पुनः पुनः विषयः अयम् अस्माभिः प्रोक्तः। तथैव सर्पि कुडवम कुत्र टीकायां सर्पि तत्र सर्पि कुडवम इति पर्याप्तं मम भाति। कुडव इति परिच्छेदक विशेषः। तत्र किं भवति? कुडव शब्दात् यदि परिमाणार्थे प्रथमा क्रियते तर्हि प्रमाणे अभेदेन अन्वयः। कुडवा भिन्नं यत् परिमाणं पुनश्च स्वर्थस्य परिमाणस्य
परिच्छेद्य परिच्छेदक भाव संबंधेन तत्र सर्पी पदार्थे अन्वय, यदा सर्पी पदार्थे अन्वय क्रियते तत्परिच्छिन्नम सर्पी, मतलब ये घी कितना है, एक कुडव घी है, माने एक कुंडी घी है। कुडव एक परिमाण पुराने समय का है। यह बतलाने के लिए पदार्थस्य कुडव पदार्थस्य परस्परम अन्वयः संजातः, परस्परम अन्वयः संजातश्चेत् व्यपेक्षा रूपम सामर्थ्यम आगतम, व्यपेक्षा रूपम सामर्थ्यम यदा आगतम तदा इस व्यपेक्षा रूपम गृह्यते इति कौमुद्याम चर्चितम। एवंच व्यपेक्षा रूपम सामर्थ्यम आदाय सर्पी कुडवम इत्यत्र षत्वापत्तिः, अतः षत्वं भवेत् इति आपादरोति। इदानीं हरिदीक्षितः स वदति इदं दूषणं नास्ति। कुतः इदं दूषणं नास्ति? तिरसो अन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इति अनुवर्तते। व्यवस्थित विभाषा, व्यवस्थित विभाषया कार्यत्रयं भवति, क्वचित् कार्यं भवति, क्वचित् सर्वथा कार्यं न भवति, क्वचित् विकल्पेन कार्यं भवति। अत्र प्रकृति इति समाधानं हरिदीक्षितेन दत्तम् इति दिक्। इदानीं दिगमात्रं दीक्षित मते इयम् एका दिशा वर्तते। एतावत् पर्यन्तं दीक्षितस्य मतं प्रतिपादितम्। एकः अन्यः अपि विषयः युज्यते मया। द्रोणः व्रीहि इति वाक्यस्तु जाति विवते, तदा द्रोणो व्रीहयः इति वाक्य प्रयोगः करणीयः। यतो हि एक धान एक व्रीहि द्रोण परिच्छिन्न नहीं हो सकता है, द्रोण बड़ा मापक है उसमें, इसलिए द्रोणो व्रीहि ये जो प्रयोग है यह जाति विवक्षा में है। व्यक्ति विवक्षायान्तु द्रोणो व्रीहयः इति प्रयोगः भवति इति सिद्धांत रत्नाकरे असु अयम विषयः प्रतिपादितः वर्तते। हाँ, कोई पूछ रहा था कुछ, क्या करें? मैं ही तो ये द्रोणो व्रीहिमाणय इत्यादि से क्या माताजी कुछ बोल रही है? रुकिए माताजी। हाँ बोलने दीजिए। द्रोणो व्रीहि ये प्रथमा विभक्त्यंत का ही प्रयोग होगा। द्रोणम व्रीहिम द्रोणेन व्रीहिना नहीं, आपने विषय समझा नहीं। माने द्रोण हमें प्रथमा रख करके व्रीहि में विभक्ति नहीं बदल सकते हैं। अच्छा, द्रोण पद की द्रोण परमित में कोई आपत्ति नहीं है। द्रोण का अर्थ जब द्रोण परमित कर देंगे तब तो अभेदान में हो गया ना। तदा तु द्रोणम व्रीहिमान द्रोणेन व्रीहिणा इत्यादि प्रयोगा भवितुमर्हन्ति, तत्र विवादः नास्ति। तस्मिन् काले ईदृशाः प्रयोगाः न भवन्ति इति ग्रंथकारः प्रतिपादयति। अवगतम गुरुजी? व्यवस्थित भाषा तो कुछ नहीं, उसको विचार किया गया है, वो अन्यत्र भी होता है। मैं समझ गया आपका। गलत ग्राह इत्यादि में ही पाते हैं लक्ष्मी टीका, जहाँ पर अवंग स्फोटायनस्य है ना इंद्रिय च, वहाँ चर्चा किया, अन्यत्र भी लगता है। ये जो है परिगणन बहुत तरह। चलिए समाधान किया, चलिए आगे समाधान किया। हेलो, वहाँ माता जी उपलक्षण माने अन्यत्र भी होता है, यद्यपि भाष्यकार ने कहा है वो सब गिनाए हैं कहाँ कहाँ, इसलिए अन्य भाषा तो बहुत जगह है, बहुत जगह है, इसलिए ना वहाँ कराऊं देखने के लिए। ठीक है, चलिए आगे चलते हैं। अब ये तावत् पर्यंतम दीक्षित मतम प्रतिपाद पितामहस्य मतम प्रतिपाद्य गुरु तु नहीं वासित तस्य पौत्र आसीत् हरिदीक्षित इदानीं तन मतम खंडयति। इदानीं भट्टोजि दीक्षितेन परिमाण विषये यत् किंचिदपि प्रतिपादितं तन्नैव युक्तं। भाष्यं यत् प्रतिपादनं दीक्षितस्य तत्सर्वं भाष्य विरुद्धम्, अतः दीक्षित मतम न युक्तं। परिमाण ग्रहणस्य किं वस्तुतः प्रयोजनम् एतत् सर्वम् इदानीं हरिदीक्षितः वक्तुम् अग्रे सरति। तदेव वदति वस्तुतस्तु किंसा परिमाणे इत्यस्य परिमाणे वर्तमानात् प्रातिपदिकात् इत्येव अर्थः। अत्र पश्यतु, एकः विषयः सर्वैरवगन्तव्यः, सबको एक बात जान लेनी चाहिए। बार बार मैं कहता हूँ, प्रातिपदिकार्थ मात्रे प्रथमा से जहां प्रथमा होती है प्रातिपदिकार्थ होता है, अलग कोई अर्थ नहीं होता है। लिंग मात्रे से भी जब प्रथमा होगा तो लिंगाधिक्य में प्रथमा होते होते कहाँ होता है? स्वार्थ में होता है, प्रातिपदिकार्थ में होता है। अलग से केवल लिंग अर्थ उसका नहीं होता है। ये आपको विषय मालूम है कि जो परिमाण अर्थ में प्रथमा होती है वो प्रातिपदिकार्थ में नहीं होती है। वो प्रातिपदिकार्थ को छोड़ करके स्वतंत्र परिमाण सामान्य अर्थ में होती है। ये वस्तु स्थिति है प्राचीन के अनुसार, दीक्षित के अनुसार, कि परिमाण में होने वाली प्रथमा प्रातिपदिकार्थ में नहीं होती है, अपितु परिमाण सामान्य में स्वतंत्र रूप से होती है, ऐसा। और 90 लोग कहते हैं नहीं, प्रातिपदिकार्थे प्रथमा से जैसे प्रथमा प्रातिपदिकार्थ में है, लिंग मात्रे से प्रथमा जैसे प्रातिपदिकार्थ में है, वैसे ही परिमाण मात्रे प्रथमा, इससे होने वाली प्रथमा विभक्ति भी परिमाण अर्थ में नहीं होती है, अपितु प्रातिपदिकार्थ में ही होती है।
और परिमाण मात्रे का भी अर्थ प्रातिपदिकार्थापेक्षया लिंगापेक्षया यत्र परिमाण मात्रम अधिकम भासते ततः स्वार्थे प्रथमा स्वातंत्रेण प्रथमा भवति इति परिमाण मात्रे इत्यस्य अर्थो नास्ति। परिमाण मात्रे प्रथमा का अर्थ है प्रातिपदिकार्थ की अपेक्षा, लिंग की अपेक्षा, जहां परिमाण केवल अधिक भाषित हो रहा हो, ऐसे प्रातिपदिक से भी प्रातिपदिकार्थ मात्र में प्रथमा होती है। सु का अलग से कोई परिमाण अर्थ नहीं है, ऐसा 90 लोग कहते हैं। और इसका उदाहरण ठीक नहीं है, इसका उदाहरण भी एक एक पद होना चाहिए। द्रोणः, खारी, आढ़कम, एक पद ही उदाहरण देना चाहिए, वाक्य उदाहरण नहीं देना चाहिए। मतलब इष्ट शाब्द बोध के लिए परिमाण ग्रहण नहीं है, अपितु द्रोणः, खारी, आढ़कम में परिमाणाधिक्य में प्रथमा किसी से नहीं प्राप्त थी। प्रातिपदिकार्थ मात्रे प्रथमा से भी प्राप्त नहीं थी, लिंग मात्रे प्रथमा इस अंश से भी प्रथमा नहीं प्राप्त थी। अतः परिमाणाधिक्य में प्रथमा हो जाए, इसके लिए सूत्र में परिमाण ग्रहण किया गया है। इष्ट शाब्द बोलिए बोलिए। लिंग मात्राध्याधिक्य में आदिपद दिया है। उससे जैसे लिंग मात्रम अधिकम भासते, इसी तरह परिमाण मात्रम अधिकम भासते, ऐसे दीक्षित के मत में नहीं होगा? नहीं आदिपद वैसा नहीं है उनका प्रतिपादन। इतना बड़ा ग्रंथ अब सुन लिए, ये मनोरमा उन्हीं का ग्रंथ है ना, इसीलिए आदि पद का पाठ लोग वहां अनुचित मानते हैं लक्ष्मी टीकाकार ने, देखिएगा। और दूसरी बात क्या है, हम लोग आदि पद सार्थक है, हमने ऐसा लिखा स्त्रीत्व वृत्ति स्त्रीतत्वादि लेना है, लेकिन ये व्याख्यान हमारा वाला बहुत ठीक नहीं है। इसीलिए कि जैसे स्त्रीत्व है तो स्त्री तत्व तो नामत्रियक आएगा ही जी, उसके लिए अलग से कहने की जरूरत नहीं। लेकिन हमने ऐसा लिख दिया था कि आदि पद का सार्थकता जैसे तैसे कर दिया जाए, लेकिन जैसा उन्होंने सभापति शर्मा उपाध्याय जी ने लिखा है वही व्याख्या ज्यादा उचित है जी। क्योंकि जैसे संबंध की चर्चा के लिए अलग हम कुछ नहीं कहते हैं, तो आदि पद क्यों देना, आप पढ़िएगा लक्ष्मी टीका में लिखा है जी, ठीक है, इसकी चर्चा भी किया है, ठीक है। अब प्रश्न ये है, इदानीम अयं प्रश्नः समायाति दीक्षित प्रतिपादितम मतम कथम न युक्तम तत्र वदति इदानीम भाष्य विरोधात्। भाष्ये प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रस्य स्थाने पूर्वम एकम लघुभूतम वचनम दत्तम अभीते प्रथमा अनेनैव वार्तिकेन सर्वत्र प्रथमायां सिद्धायां एतावत् लंबायमानं सूत्रं मास्तु इति भाष्यकृता तत्र आशंकितम् उक्तम् एवंच प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रं मास्तु अभीते प्रथमा इत्येव सूत्रवस्तु। यथा रामः गच्छति, अत्र गच्छति इत्यत्र ती प्रत्ययेन अभीतः कर्ता, अतः कर्तरी प्रथमा। रामेण ग्रामो गम्यते, गम्यते इत्यत्र ते प्रत्ययेन अभीतं कर्म, अतः तद्वाचकात् ग्राम प्रातिपदिकात् प्रथमा। एवंच अभीते प्रथमा लघुभूतं वचनं क्रियताम् एतावत् लंबायमानं वचनम् अनावश्यकम् इति भाष्यकृता तत्र प्रतिपादितम्। प्रतिपाद्य च इदं वार्तिकं पुनः अत्र दूषणम् आह प्रासादे आस्ते। अभीते प्रथमा इति उच्यमाने प्रासादे आस्ते इत्यत्र प्रथमा स्यात्। कुतः अत्र आस्ते इत्यत्र त प्रत्ययेन यद्यपि कर्ता उच्यते अधिकरणं नोच्यते, किंतु प्रासाद शब्दे यह घय प्रत्ययः तेन अधिकरणम् उक्तम्, अतः उक्तत्वात् अत्र प्रथमा प्राप्नोति इति आशंक्य वार्तिकान्तरम् उक्तम् अस्तु तर्हि तिङ् समानाधिकरणे प्रथमा। इदं वार्तिकं भाष्ये प्रतिपादितम् तिङ् समानाधिकरणे प्रथमा। यत्र तिङ् समानाधिकरण्यं तस्मात् प्रातिपदिकात् प्रथमा। अस्य समन्वयः सरलः वर्तते। पश्यतु, यथा घटः अस्ति, अस्ति इत्यत्र तिङ् वर्तते ति प्रत्ययः, तत्र तिङ् वाच्यं कारकं कर्तृकारकं, तादृश कर्तृकारकं घट पदार्थः, तद्वाचकं प्रातिपदिकं घटेति प्रातिपदिकं, अतः तिङ् समानाधिकरण्यं घट प्रातिपदिके वर्तते। यतो हि तिङ् वाच्य कारक वाचकत्वं
घट प्रातिपदिके अस्तिति कृत्वा तत्र प्रथमा जायते। तथैव रामः पठति, पठति इत्यत्र ति प्रत्ययः तिङ् वर्तते। तिङ् वाच्यं कारकं कर्तृकारकं, तच्च कर्तृकारकं राम, राम पदार्थः, तदवाचकं प्रातिपदिकं रामेति प्रातिपदिकं, तस्मात् प्रथमा। रामेण ग्रामो गम्यते, गम्यते इत्यत्र तिङ् वर्तते ते, तदवाच्यं कारकं कर्म कारकं, तच्च कर्म कारकं ग्राम पदार्थः, तदवाचकं प्रातिपदिकं ग्रामेति प्रातिपदिकं, अतः तस्मात् प्रथमा। एवंच तिङ् वाच्य कारक वाचकत्व रूपं सामानाधिकरण्यं यस्मिन् प्रातिपदिके तस्मात् प्रातिपदिकात् प्रथमा विभक्तिर्जायते। इदानीं प्रासादे आस्ते इत्यत्रापि दोषः नास्ति। कुतः? आस्ते इत्यत्र ते प्रत्ययः कर्तरि वर्तते, कर्तृवाचकं प्रातिपदिकं रामादि प्रातिपदिकं, तस्मात् प्रथमा भवति। प्रासाद शब्दात् प्रथमा विभक्तिर्न भवति इति समाधानं तत्र भाष्यकृता दत्तम्। इत्थं यदा नीलः घटः अस्ति इति उच्यते, किमुच्यते? नीलः घटः। अत्र पश्यतु, तिङ् वर्तते अस्ति इत्यत्र ति, तदवाच्यं कारकं कर्तृकारकं, कर्ता च घटः। तत्र अभेदेन अन्वितः नील पदार्थः अपि कर्ता, यतो हि तादात्म्यम् अभेदः तत्र वर्तते, सामानाधिकरण्यं वर्तते। अतः कर्तृकारकं यथा घट तथैव नील, तदवाचकं प्रातिपदिकं नील प्रातिपदिकं घट प्रातिपदिकं, तस्मात् प्रथमा। अर्थात घट पदार्थे यावन्त्यपि सामानाधिकरणेन विशेषणानि भवन्ति, तदवाचकेभ्यः सर्वेभ्यः प्रथमा विभक्तिर्भवति। नीलः सुन्दरः, तत्र पटः एवं क्रियते चेत् सर्वत्र प्रथमा विभक्तिर्जायते। एवं स्थिति। राज्ञः पुरुषः इत्यत्र पश्यतु, राज्ञः पुरुषः अस्ति, अत्र अस्ति इत्यत्र तिङ् सामानाधिकरण्यं पुरुषे न तु राजनि, अतएव पुरुष प्रातिपदिकात् प्रथमा, राजन प्रातिपदिकात् प्रथमा नास्ति। अतः तिङ् समानाधिकरणे प्रथमा इत्यनेन सर्वत्रः वदति। किन्तु इदानीं यदि परिमाणार्थे प्रथमा उच्यते, परिच्छेद्य परिच्छेदक भावेन अन्वयः क्रियते, तदा भाष्य विरोधः। पश्यतु, प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति यथा न्यास पक्षे द्रोणो ब्रीहि इत्यत्र परिमाणार्थे प्रथमायां परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः भवता इति वार्तिक सत्वे तत्र प्रथमा न भवति। अतः फलभेदः, फलैक्य प्रत्याख्यानं न तु फलभेदे। अतः तिङ् समानाधिकरणे प्रथमा इति लक्षणेन साकं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति लक्षणस्य एकवाक्यता सामंजस्यं न दृश्यते। कथं? पश्यतु, यथा राज्ञः पुरुषः अस्ति इत्यत्र तिङ् सामानाधिकरण्यं पुरुषे अस्ति, तत्र प्रथमा जायते, किन्तु वैयधिकरण्येन तत्र अन्वयः वर्तते राज पदार्थस्य, तत्र प्रथमा न भवति। तत्र तिङ् सामानाधिकरण्यं नास्ति। द्रोणो बृहिरस्ति, अस्ति इति उच्यतां, तदा अस्ति इत्यत्र तिङ् ति, तदवाच्यं कारकं कर्तृकारकं, कर्तृकारकं च ब्रीहि पदार्थः न तु द्रोण पदार्थः। अतः तदवाचकं प्रातिपदिकं ब्रीहि प्रातिपदिकं, तत्र तिङ् सामानाधिकरण्यं वर्तते, तत्र प्रथमा जायते। किन्तु द्रोणस्तु परिच्छेद परिच्छेदक भावेन भेदेन अन्वेति, अभेदान्वयी नास्ति, अतः स कर्ता नास्ति। अतः तिङ् वाच्य कारक वाचकत्वं तत्र द्रोण प्रातिपदिके नास्ति, तिङ् सामानाधिकरण्यं नास्ति, अतः तत्र प्रथमा इदानीं न भवति। यदा तिङ् समानाधिकरणे इति वार्तिकं, तदा तत्र प्रथमा नास्ति। यदा च प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा, तदा तत्र प्रथमा भवति। ईदृशः शाब्दबोधः जायते, अतः एक वाक्यता न भवति। तत्र एक वाक्यता भंगः,
उभयोः वचनयोः परस्परं सामंजस्यं न भवति, अतः तिङ् समानाधिकरणे प्रथमा इति वचन विरोधात् परिमाण ग्रहणस्य इत्थं प्रयोजनं प्रतिपादयितुं न युक्तम्। बहुत सुंदर है। ठीक है माता जी, बहुत सुंदर है। तर्हि इदानीं प्रश्नः, परिमाण ग्रहणस्य भवन मते कथं सार्थक्यम्? यदि तत्प्रयोजनं नास्ति तर्हि द्रोण शब्दात् प्रातिपदिकार्थे प्रथमा सिद्ध्यति, लिंग मात्रे वा प्रथमा सिद्ध्यति, परिमाण ग्रहणस्य का आवश्यकता? तदा इदानीं दीक्षितः हरिदीक्षितः वदति भो तत्र तट शब्दस्य त्रयः अर्थाः सन्ति। के? तटः तटत्वं पुंस्त्वादिलिंगम्। द्रोण शब्दे तथा नास्ति। अत्र द्रोण शब्दे एकः द्रोण पदार्थः, द्वितीयः द्रोणत्वं पदार्थः, तृतीयः पुंस्त्वं, चतुर्थः परिमाण पदार्थोपि द्रोण प्रातिपदिकस्य वाच्यः। ये जान लीजिएगा आप लोग, थोड़ा सा ये अंतर अनुभव विरुद्ध है। मैंने लिखा एक लेख में, लेकिन ये की मजबूरी है। भाष्य की संगति तभी होगी जब ये कल्पना करेंगे, और कोई मार्ग दिखता नहीं है। यद्यपि ये कल्पना लोकानुभव से ठीक नहीं लगता है, वो शादी से ठीक नहीं लगता है, और हम ही नहीं कह रहे हैं, इसको पदमंजरी कार ने भी लिखा है। तत्र ही परिमाण ग्रहणम चिंत्य प्रयोजनम। इसी बात को लेकर के हमने भी एक लेख में लिखा है, आप उस लेख को जरूर पढ़िएगा। वस्तुतः बात क्या है, यदि ये कल्पना न करें, एक चीज पहले हम बता देते हैं, तब उसके बाद इस पर चर्चा करेंगे विषय। ये कहते हैं कि जैसे तट प्रातिपदिक का तट, तटत्व और पुंस्त्वादि लिंग तीन ही होते हैं, वैसे द्रोण में नहीं। द्रोण में द्रोण, द्रोणत्व, पुंस्त्व और परिमाणत्वेन परिमाण भी अधिक अर्थ होता है। मतलब घटा जब हम बोलते हैं तो पुंस्त्व घटत्व उभय विशिष्टा घट ये बोध होता है। लेकिन द्रोण जब हम कहते हैं तो वहां प्रतीति होती है परिमाणाभिन्न पुंस्त्व विशिष्टा द्रोण, इतना अर्थ प्रतीति होती है। माने द्रोण प्रातिपदिक का वाच्य केवल द्रोण नहीं है, अपितु परिमाणाभिन्न द्रोण है, इतना अर्थ है द्रोण का। तो कहते हैं फिर भी क्या दिक्कत है, मान लो तब तो परिमाण भी नियतो उपस्थितिक है, परिमाण भी हर जगह प्रतीत होगा, तो भी प्रातिपदिकार्थ मात्रे प्रथमा हो जाएगी, परिमाण ग्रहण की क्या जरूरत है। तब यहाँ नागेश और हरिदीक्षित कहते हैं कि प्रातिपदिकार्थ शब्द से लिया है वह भाष्य विरुद्ध है, सूत्र विरुद्ध है। से आपने कहा नियत, लेकिन नागेश कहते हैं कि लिंग। अरे कौन बोल रहा है भाई? परस्पर में बात क्यों करते हैं आप लोग? कोई दिक्कत हो तो बोलिए। हेलो, आप अपने में बात करेंगे फिर दिक्कत होगी, दूसरे श्रोता को दिक्कत होती है। हाँ अब ठीक है, ठीक है, चले आगे। अब एक कहते हैं कि यहाँ पर प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे लिंग ग्रहणम कृतम, लिंग ग्रहण सामर्थ्यात् प्रातिपदिकार्थ शब्देन नियतोपस्थितिका अर्थः गृह्यते इति दीक्षितेन प्रोक्तम। नागेशः हरिदीक्षितः वदति इयं कल्पना कपोल कल्पना, त्वया इयं कल्पना कृता, वस्तुतः शास्त्र सम्मता इयं कल्पना नास्ति। इदं तु सत्यम लिंग ग्रहणम व्यर्थम, किंतु लिंग ग्रहण सामर्थ्यात् अत्र द्विकम प्रातिपदिकार्थः गृह्यते। इसमें गौर करिएगा, लिंग ग्रहण व्यर्थ है, लिंग ग्रहण को व्यर्थ मान करके नियतोपस्थिति का प्रातिपदिकार्थ की कल्पना दीक्षित करते हैं। लेकिन यह कल्पना दीक्षित और कैयट से पहले कहीं शास्त्र में नहीं है। नियतोपस्थिति का प्रातिपदिकार्थ जो है सबसे पहले कैयट की कल्पना है, उसके बाद दीक्षित ने लिया,
क्योंकि कैयट ने एक वचन लिखा है, यम अर्थम प्रातिपदिकम न व्यभिचरति सो अर्थः प्रातिपदिकार्थः, उसी को लेकर के आगे दीक्षित जी ने बढ़ा दिया। लेकिन यह किसी शास्त्र में आया हुआ नहीं है इस तरह का। लेकिन एकम प्रातिपदिकार्थः, द्विकम प्रातिपदिकार्थः, त्रिकम प्रातिपदिकार्थः, चतुष्कम प्रातिपदिकार्थः, इन सभी पक्षों की चर्चा स्वरूपाणाम और न्याय है, तो वो कल्पना करो जो शास्त्र सम्मत है। अतः लिंग ग्रहण सामर्थ्यात, यहाँ प्रातिपदिकार्थ शब्द से केवल दो ही लिए जाएंगे, प्रवृत्त निमित्तम और तदाश्रय। अब तन्मात्र बोध के लिए प्रथमा आएगी। तो अब ऐसी स्थिति में प्रातिपदिकार्थ मात्रे प्रथमा का उदाहरण दीक्षित ने जो दिया था, अलिंग और नियत लिंगक, वो सब नहीं होंगे। अब उसमें से केवल जो अलिंग शब्द है अव्यय, वही प्रातिपदिकार्थ के उदाहरण होंगे। और लिंग वाले केवल 3 शब्द, स्त्री पुम नपुंसक, जिनको लिंगक प्रवृत्ति निमित्तक शब्द कहते हैं। मतलब अब प्रातिपदिकार्थ मात्रे प्रथमा का उदाहरण होगा उच्चई निचई अव्यय और स्त्री पुम नपुंसक, ये शब्द प्रातिपदिकार्थ मात्र के उदाहरण हैं। और जो भी लिंग को कहने वाले शब्द हैं, इनके अलावा चाहे वो नियत लिंगक हो या अनियत लिंगक हो, वो सभी प्रकार के शब्द लिंग मात्रे प्रथमा का उदाहरण है। जैसे अब राम जब कहेंगे तो राम रामत्व 2 प्रातिपदिकार्थ हो गए, लिंग प्रातिपदिकार्थ नहीं, तो तदाधिक्य प्रथमा होगी। जब तटः तटी तटम कहेंगे तब प्रवृत्त निमित्त हुआ तटत्व और तदाश्रय तट, ये दोनों प्रातिपदिकार्थ होंगे। उससे अतिरिक्त लिंग जो होगा वो प्रातिपदिकार्थ नहीं होगा। अतः लिंगाधिक्य में नियत लिंगक शब्दों से अनियत लिंगक शब्दों से लिंग मात्रे प्रथमा से प्रथमा होगी। अब बात रही परिमाणक ग्रहण की, तो द्रोणः में प्रथमा तभी हो पाएगी जब सूत्र में आप परिमाण रखेंगे, क्योंकि द्रोणः कहने से द्रोण की प्रतीति होती है, द्रोणत्व की प्रतीति होती है, पुंस्त्व की प्रतीति भी होती है। अत्र प्रातिपदिकार्थः प्रवृत्त निमित्तम द्रोणत्वम तदाश्रयश्च द्रोणः तदधिकम पुंस्त्वम तदपेक्षयापि अधिकम अत्र परिमाणत्वेन परिमाणमपि प्रतीयते द्रोण प्रातिपदिकेन। अतः अत्र प्रातिपदिकार्थः द्रोणत्वम द्रोणः तदपेक्षा अधिकम पुंस्त्वम तदपेक्षापि अधिकम परिमाणत्वेन परिमाणम। अतः परिमाणाधिक्ये प्रातिपदिकार्थ मात्रे प्रथमा इत्यंशेन लिंग मात्रे प्रथमा इत्यंशेन वा प्रथमा नैव प्राप्ता। अतः परिमाणाधिक्येपि प्रथमा भवेत्। एतदर्थं भगवता पाणिनिना अत्र सूत्रे तत्र परिमाण ग्रहणं कृतं, न तु इष्ट शाब्द बोधाय। इदानीं परिमाणाधिक्ये प्रथमा भवति, किन्तु सा प्रथमा प्रातिपदिकार्थे। अतः द्रोणः व्रीहि इति प्रयोगः इदानीं कर्तुं न शक्यते, यतो हि द्रोणः इत्यत्र प्रातिपदिकार्थे प्रथमा। इदानीं द्रोणस्य व्रीहौ अभेदान्वयः स्यात्, द्रोणा भिन्नः व्रीहि, अतः अयं प्रयोगः न भवति। प्रयोगस्तावत् द्रोणः अस्ति, व्रीहि अस्ति, खारी अस्ति, अयमेव प्रयोगः। उदाहरणम् एवञ्च यदा द्रोणः अस्ति इति प्रयोगः तदा पश्यतु अत्र प्रातिपदिकार्थे प्रथमा भवति। पुनश्च तिङ् समानाधिकरणे प्रथमा इति हेलो हेलो आ रही आवाज गुरुजी? हम माता जी कुछ बोल रही हैं। हेलो माता जी। हम नहीं बोल रहे हैं, और कोई बोल रहा है। अरे बीच में मत बोलिए आप लोग अनावश्यक। हम नहीं बोल रहे हैं, हम तो सुन रहे हैं। क्यों? जी जी माता जी। तो ऐसा जब करेंगे तो परिमाण मात्रे से प्रथमा जो होगी वो प्रातिपदिकार्थ में होगी। तब द्रोणः का अर्थ होगा परिमाणाभिन्न पुंस्त विशिष्ट द्रोण, और अस्ति क्रिया लाएंगे तो तिंग समानाधिकरण भी है। तो तिंग समानाधिकरणे प्रथमा से भी प्रथमा हो जाएगी, क्योंकि अस्ति का कर्ता स्वयं द्रोण है, इसलिए तिंग समानाधिकरणे प्रथमा से भी प्रथमा हो जाएगी। और यथान्यास पक्ष में परिमाण से भी प्रथमा हो जाएगी। इसलिए इस वार्तिक के साथ एक वाक्यता बनाने के लिए परिमाण ग्रहण का जो दीक्षित ने फल दिया या लिंग ग्रहण से जैसा प्रातिपदिकार्थ लिया वो सब भाष्य विरुद्ध है, ऐसा नहीं करना चाहिए।
यद्यपि एक चीज आप लोगों को बता दूं कि द्रोणः ब्रीहि में द्रोण और सु दोनों को मिला करके द्रोणाभिन्नम परिमाणम में दीक्षित अर्थ करते हैं। नागेश के यहां केवल द्रोण का ही अर्थ है, परिमाणाभिन्न द्रोण प्रातिपदिक का ही अर्थ है, ये भेद है। लेकिन ये अनुभव विरुद्ध है। घटः कहने से द्रव्याभिन्न घटः ऐसा थोड़े होता है, ऐसा कहीं प्रतीति तो होना नहीं चाहिए। द्रोण कहने से परिमाणाभिन्न द्रोण ऐसा कहने की कोई आवश्यकता नहीं है। परिमाणादि की प्रतीति तो प्रकरण से हो जाएगा, लेकिन ऐसा इसलिए करना है, नहीं तो परिमाणक ग्रहण का जो फल भाष्यकार ने दिया दुनिया में कोई फल मिलेगा नहीं। यदि द्रोण का अर्थ केवल पुंस तो विशिष्ट द्रोण कह दे तब तो लिंग मात्रे से प्रथमा हो जाएगा, परिमाणक ग्रहण की आवश्यकता नहीं है। अतः परिमाणक ग्रहण की सार्थकता के लिए हमको ऐसी कल्पना करनी पड़ती है, तभी भाष्य आदि की संगति। अब हम ग्रंथ पढ़ते हैं एक बार, देखिए। वस्तुतस्तु तिंग समानाधिकरणे प्रथमेति लक्षणिक वाक्यतया परिमाणे इत्यस्य परिमाणे विद्यमानात् प्रातिपदिकात् इत्येव अर्थः। प्रातिपदिकात् इत्येव अर्थः मतलब परिमाणे विद्यमानात् प्रातिपदिकात् स्वार्थे प्रथमा, न तो परिमाणार्थे प्रथमा। न च प्रातिपदिकार्थत्वात् सिद्धि तदा वदति भो अत्र प्रातिपदिकार्थ मात्रे प्रथमा इत्यनेन सिद्धि तदा वदति नैव। प्रातिपदिकार्थ शब्देन प्रवृत्त निमित्त तदाश्रय द्रव्योरेव अत्र प्रातिपदिकार्थ पदेन ग्रहणात्। सूत्रे लिंग ग्रहणमस्ति, अतः प्रातिपदिकार्थ शब्देन केवलं द्वयस्य ग्रहणं। कस्य कस्य त्रयी प्रवृत्त निमित्तस्य तदाश्रय द्रव्यस्य च। लिंगादीनां प्रातिपदिकार्थ शब्देन ग्रहणं नास्ति, अतः प्रातिपदिकार्थ मात्रे प्रथमा इत्यस्य तदेव उदाहरणं भवति यत्र केवलं प्रवृत्त निमित्त तदाश्रय द्वयस्य बोधः। यथा उच्चैः स्थिति प्रातिपदिकेन सर्वदा उच्चैः उच्चैस्त्वं द्वयस्य बोधः अत्र तत्र प्रथमा भवति। स्त्री इति शब्दात् स्त्रीत्वं स्त्री एतद्द्वयस्य बोधः तत्र प्रथमा। अन्ये जे शब्दाः सन्ति घटपटादयः नियतलिंगकाः वा तेभ्यः सर्वेभ्यः लिंगमात्रे प्रथमा इत्यंशेन प्रथमा जायते। कुतः तत्र प्रातिपदिकार्थः प्रवृत्त निमित्तं घटत्वं तदाश्रयः घटः तदतिरिक्तम् इदानीं लिंगम्, अतः तत्र लिंगाधिक्ये प्रथमा। तत्र नियतलिंगकः शब्दः अनियतलिंगकः वा शब्दः उभयत्रापि लिंगमात्रे प्रथमा इत्यंशेन प्रथमा जायते। पुनः इदानीं परिमाणग्रहणं किमर्थं? यत्र प्रवृत्त निमित्तं तदाश्रयः तदधिकं लिंगं ततोपि अधिकं परिमाणं तत्र प्रथमा विधानाय परिमाणग्रहणं। यथा द्रोण शब्दे परिमाणाभिन्न पुंस्त्व विशिष्ट द्रोण अर्थः भवति, अर्थात द्रोण शब्दः प्रवृत्त निमित्तं द्रोणत्वं तदाश्रयं द्रोणम् अथ च परिमाणं पुंस्त्वं लिंगम् एतावतः अर्थान् वदति। एवंच अत्र प्रवृत्त निमित्तं द्रोणत्वं तदाश्रयः द्रोणः तदधिकं लिंगं पुंस्त्वं ततोपि अधिकं परिमाणम्, अतः परिमाणाधिक्ये न केनापि प्रथमा प्राप्ता, अतः परिमाणाधिक्येपि प्रातिपदिकार्थे प्रथमा विधानाय सूत्रे भगवता पाणिनिना परिमाणग्रहणं कृतम् इति नागेशस्य अभिप्रायः। अथ च हरिदीक्षितस्यापि अभिप्रायः। न च प्रातिपदिकार्थत्वात् सिद्धि प्रवृत्त निमित्त तदाश्रय द्रव्योरेव अत्र प्रातिपदिकार्थ पदेन ग्रहणात्। द्रोणादि पदानांच द्रोणत्वादि एव प्रवृत्त निमित्तं न तु परिमाणत्वम्। केनाप्युक्तं भो? द्रोण पदस्य प्रवृत्ति निमित्त द्वयमस्तु, द्रोणत्वं परिमाणत्वं। तदा तु द्रोणत्वं तदाश्रयः परिमाणत्वं तदाश्रयः प्रातिपदिकार्थः भवति। तदा वदति नैव। द्रोणादिपदानां द्रोणत्वादि एव पदेन परिमाणत्वस्य व्यावृत्ति। द्रोणादिपदानां तत्र द्रोणत्वादि एव प्रवृत्ति निमित्तं न तु परिमाणत्वम्। अग्रे यदा द्रोणत्वं वर्ण्यते तत्र द्रोणत्वस्य विशेषणतया भासमानं यत् परिच्छेदकत्वं परिमाणत्वं तत् अस्य प्रवृत्ति निमित्तं नास्ति। अतः अत्र परिमाणम् अधिकं वर्तते। परिमाणाधिक्ये प्रथमा विधानाय अत्र परिमाण तदेव वदति। परिमाणत्वेन परिमाणं तु
लिंगवद विशेष्यान्वयी यथा द्रोण इति उच्यमाने पुंस्त्वं द्रोण रूपे विशेष्ये अन्वेति पुंस्त्व विशिष्टः द्रोणः स्वरूप संबंधेन तथैव अभेद संबंधेन परिमाणमपि द्रोण पदार्थे अन्वयी एव अतः परिमाणम अधिकम वर्तते। किंतु एका शंका भवति भो यदि परिमाणमपि द्रोण पदेनैव लभ्यते द्रोण पदस्य यदि अर्थः परिमाणाभिन्न द्रोणः तर्हि द्रोणः परिमाणमिति प्रयोगः कथम् उक्तार्थानाम् अप्रयोगः इति न्यायस्य सत्वात् तदा उच्यते द्वौ ब्राह्मणौ इतिवत् उत्पन्नम् क्वचित् उक्तार्थानवपि संग्रहो दृश्यते दुर्बद्धं सुबद्धं भवति इति न्यायेन यथा द्वौ ब्राह्मणौ ब्राह्मणौ इति उच्यमानेन द्वित्व विशिष्टौ ब्राह्मणौ इति प्रतीयते तथापि द्वौ इत्यस्य प्रयोगः तदवत् द्रोणः इति कथनेपि परिमाणार्थस्य प्रतीति तथापि परिमाणम् इति उच्यते अथवा संदेह निवृत्तये एवमपि तत्र व्याख्यानं शेखर कृतं वर्तते। अस्तु तत्र द्रोणत्व इदानीं द्रोणत्वं किमस्ति तदा उच्यते यत्ता विशेषावच्छिन्न फलादि परिच्छिन्न धान्यादि परिच्छेदकत्व समानाधिकरणः यः धर्मः स एव धर्मः द्रोणत्वम् एवमस्ति। तत्र इयान् इति उच्यते इयान् इति शब्दः यदा परिमाण विशेषस्य प्रतिपादनं विवक्षितं तदा इयान् इति उच्यते। तर्हि इयान् तु सर्वोऽपि पदार्थः भवति इयत्ता सर्वत्र वर्तते तदा उच्यते इयान् विशेषः इयत्ता विशेषः। तत्र ब्रीहि इयान् वर्तते धान्यं यद् वर्तते तस्मिन् धान्ये इयत्ता विशेषः वर्तते अतः इयत्ता विशेषावच्छिन्नं तद्धान्यं तच्च धान्यं फलादि परिच्छिन्नमपि अस्ति तादृशं यद्धान्यं तत् परिच्छेदकः द्रोणः भवति। परिच्छेदकत्वं द्रोणे यत्र द्रोणे परिच्छेदकत्वं तत्रैव द्रोणे एकः धर्म विशेषः वर्तते द्रोणत्वम् अखंडोपाधिः स एव धर्मः द्रोणत्वम्। स तु वस्तुतः परिच्छेदकत्व सामानाधिकरणेन प्रतीयमानः यः धर्म विशेषः द्रोणत्वम् स एव धर्मः द्रोण शब्दस्य प्रवृत्ति निमित्तं न तु परिच्छेदकत्वादिकम्। द्रोण तदेव द्रोणत्वादि च यत्ता विशेषावच्छिन्न फलादि परिच्छिन्न धान्यादि परिच्छेदकत्व समानाधिकरणो धर्मः। उदाहरणं तु द्रोणः खारी आढकम् इत्येव तदुदाहरणं भाष्योक्तं साधु। तर्हि द्रोणो ब्रीहीति वाक्यस्य का गतिः अभेदान्वयः स्यात् तदा उच्यते द्रोणपदस्य द्रोणपरिमिते लक्षणां कृत्वा कथंचित् यदि इदं वाक्यमस्ति यदि लोके अस्य वाक्यस्य प्रयोगः अस्ति प्रयोगे संशयः ग्रंथकारस्य यदि एवं विधा प्रयोगः अस्ति तदा द्रोणपदस्य द्रोणपरिमिते लक्षणां विधाय अभेदान्वयं च कृत्वा अस्य वाक्यस्य साधुत्वं प्रतिपादनीयं साक्षात् अस्य वाक्यस्य साधुत्वं वक्तुं न शक्यते। तदेव वदति द्रोणो ब्रीहीरिति तु सिंहो माळवकः इतिवत् लक्षणया साधु। यथा सिंहो माळवकः इति प्रयोगः भवति तत्र सिंहपदस्य सिंहसदृशे लक्षणां विधाय सिंहसदृशा भिन्नः माळवकः इति अभेदान्वय बोधः तथैव द्रोणपदस्य द्रोणपरिमिते लक्षणां विधाय द्रोणपरिमिता भिन्नो ब्रीहि एवं बोधः कर्तुं शक्यते लक्षणया यदि अयं प्रयोगः लोके अस्ति तदा। किन्तु तत्र प्रयोगे संशयः भाति ग्रंथकारस्य। द्रोणो ब्रीहीरिति तु सिंहो माळवकः इतिवत् लक्षणया साधु। इदानीं तत्र यथा नैयायिकैः लक्षणायाः स्वरूपम् उच्यते तथा मनमते लक्षणायाः स्वरूपं नास्ति। मनमते लक्षणा तावत् शक्यतावच्छेदकारोपेव। अस्तु इदानीम् अस्य वर्णनं तु बहु अपेक्षितं यतो यद्य 11 वादनादेव अस्माभिः क्वचित् व्याख्यानं दत्तम् अतः अत्रैव विरमामः। गतदिने पुनः एतद् विषये समयोपि संज्ञा। इदानीं किम् आसीत् क्वचित् व्याख्यानम् आसीत् धात्वर्थ विषये तद्विषयेपि बहुधा प्रोक्तम्। अस्तु लक्षणा विषये गतदिने किञ्चित् ब्रूमः।
बहुत अच्छा। माता जी प्रणाम, प्रणाम माता जी। तुम्हारी अभी थकने